श्रीमद्वाल्मीकि रामायणं बालकाण्डम् 61तमः सर्गः। विश्वामित्रो महातेजाः प्रस्थितान् वीक्षितान् ऋषीन् अब्रवीत् नरशार्दूल सर्वान् वनवासिनः। महाविघ्नः प्रवृत्तो अयं दक्षिणामास्थितो दिशम् अन्यां प्रपथ्यामः तत्र तप्स्यामहे तपः। पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः सुखं तद्धि तपोवनम्। एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः तप उग्रं दुरादर्शं तेपे मूलफल अशनः। एतस्मिन्नेव काले तु अयोध्याधिपतिः महान् अम्बरीष इति ख्यातः यष्टुं उपचक्रमे। तस्य वै यजमानस्य पशुम् इन्द्रः जहारः प्रणश्चेतो पशौ विप्रः राजानमिदम् अब्रवीत्। पशुः अव्याहृतः राजन् प्रणश्चः तव दुर्नयात् अरचितारं राजानं घ्नन्ति दोषा नरेश्वर। प्रायश्चित्तं महद् हि एतत् नरं वा पुरुषर्षभ आनयस्व पशुं शीघ्रं यावत् कर्म प्रवर्तते। उपाध्याय वच श्रुत्वा स राजा पुरुषर्षभः अन्वियेष महाबुद्धिः पशुं गोभिः सहस्रशः। देशान् जनपदान् स्थान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणः महीपतिः स पुत्रसहितं तात स भार्यां रघुनन्दन भृगुतुङ्गे सम आसीनं रुचिकं सन्ददर्शः। तमुवाच महातेजाः प्रणम्य विप्रसाद्य च महर्षिं तपसा दीप्तं राजर्षिः अमितप्रभः पृष्ट्वा सर्वत्र कुशलं रुचिकं तम् इदं वचः। गवां शतसहस्रेण विक्रीणीषे सुतं यदि पशोः अर्थे महाभाग कृतकृत्योऽस्मि भार्गव। सर्वे परिगता देशाः यज्ञं न लभे पशुं दातुः महसि मूल्येन सुतं एकमितः मम। एवमुक्तः महातेजा रुचिकः तु अब्रवीत् वचः न अहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन। रुचिकस्य वचः श्रुत्वा तेषां माता महात्मना उवाच नरशार्दूलम् अम्बरीषम् इदं वचः अविक्रेयं सुतं ज्येष्ठं भगवान् आह भार्गवः। ममापि दयितं विद्धि कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव। प्रायेण हि नरश्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः मातॄणां च कनीयां सह तस्मात् रच्ये कनीयसम्। उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनक्षेपः स्वयं राम मध्यमः वाक्यमब्रवीत्। पिता ज्येष्ठम् अविक्रेयं माता च आह कनीयसं विक्रेयं मध्यमं मन्ये राजपुत्र नयस्व माम्। अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिः रत्नराशिभिः गवां शतसहस्रेण शुनक्षेपं नरेश्वरः गृहीत्वा परमप्रीतः जगाम रघुनन्दन। अम्बरीषः तु राजर्षि रथम् आरोप्य सत्वरः शुनक्षेपं महातेजा जगाम आशु महायशा। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 61तमः सर्गः। सीतारामाभ्यां नमः। 62तमः सर्गः। शुनक्षेपं नरश्रेष्ठः गृहीत्वा तु महायशाः व्यश्रमत्पुष्करे राजा मध्याह्ने रघुनन्दन। तस्य विश्रममाणस्य शुनक्षेपः महायशाः पुष्करं श्रेयम् आगम्य विश्वामित्रं ददर्शः। तप्यन्तं ऋषिभिः सार्धं मातुलं परम आतुरः विषण्णवदनः दीनः तृष्णया च श्रमेण च पपात अंके मुनेः राम वाक्यं च इदमुवाचः। न मे अस्ति माता न पिता ज्ञातयः बान्धवाः कुतः त्रातुमर्हसि मां सौम्य धर्मेण मुनिपुङ्गव। त्राता त्वं हि नरश्रेष्ठ सर्वेषां त्वं हि भावनः। राजा च कृतकार्यः स्यात् अहं दीर्घायुः अव्ययः स्वर्गलोकम् उपअश्नीयां तपस्तप्त्वा हि अनुत्तमं समेनातः हि अनाथस्य भव्येन चेतसा पिता इव पुत्रं धर्मात्मन् त्रातुम् अर्हसि किल्बिषात्। तस्य तद्वचनं श्रुत्वा विश्वामित्रः महातपाः सान्त्वयित्वा बहुविधं पुत्रानिदम् उवाचः। यत्कृते पितरः पुत्रान् जनयन्ति शुभ अर्थिनः परलोकहितार्थाय तस्य कालो अयमागतः। अयं मुनिसुतः बालः मत्तः शरणमिच्छति अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः सर्वे सुकृतकर्माणः सर्वे धर्मपरायणाः। पशुभूता नरेन्द्रस्य तृप्तिम् अग्नेः प्रयच्छत
नातवांश्च शुनशेपः यज्ञश्च अविघ्नतः भवेत्। देवताः तर्पिताश्च स्युः मम चापि कृतं वचः। मुनेः तद्वचनं श्रुत्वा मधुच्छन्दादयः सुताः स अभिमानं नरश्रेष्ठ स लीलम् इदम् अब्रुवन् कथम् आत्मसुतान् हित्वा त्रायसे अन्यसुतं विभो अकार्यम् इव पश्यामः श्वमांसम् इव भोजने। तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनः व्याहर्तुम् उपचक्रमे। निस्साद्वसंयिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रम्यतो मद्वाक्यं दारुणं रोमहर्षणं। श्वमांसभोजिनः सर्वे वासिष्ठा इव जातिषु पूर्णं वर्षसहस्रं तु पृथिव्याम् अनुवत्स्यथ। कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरः तदा शुनश्शेवमुवाच आर्थं कृत्वा रक्षां निरामयं पवित्रपाशैः आबद्धः रक्तमाल्यानुलेपनः वैष्णवं यूपमासाद्य वाग्भिः अग्निम् उदाहर। इमे च गाते द्वे दिव्ये गायेथा मुनिपुत्रक अम्बरीषस्य यज्ञे अस्मिन् ततः सिद्धिम् अवाप्स्यसि। शुनक्षेपः गृहीत्वा ते द्वे गाते सुसमाहितः त्वरया राजसिंहं तम् अम्बरीषम् उवाचः राजसिंह महाबुद्धे शीघ्रं गच्छावहे वयं निवर्तयस्व राजेन्द्र दीक्षां च समुदाहर। तद्वाक्यं ऋषिपुत्रस्य श्रुत्वा हर्षसमन्वितः जगाम नृपतिः शीघ्रं यज्ञवाटम् अतन्द्रितः। सदस्य अनुमते राजा पवित्र कृतलक्षणम् पशुं रक्ताम्बरं कृत्वा यूपेतं सम् अबन्धयत्। स बद्धः वाग्भिः अग्रयाभिः अभितुष्टावच वैसुरौ इन्द्रम् इन्द्रानुजं चैव यतावत् मुनिपुत्रकः। ततः प्रीतः सहस्राक्षः रहस्यस्तुतितोषितः दीर्घमायुः तदा प्रादात् शुनक्षेपाय वासवः। स च राजा नरश्रेष्ठ यज्ञस्य च समाप्तवान् फलं बहुगुणं राम सहस्राक्षप्रसादजं। विश्वामित्रो अभिधर्मात्मा भूयः तेपे महातपाः पुष्करेषु नरश्रेष्ठ दशवर्षशतानि च। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 62तमः सर्गः। सीतारामाभ्यां नमः। 63तमः सर्गः। पूर्णे वर्षसहस्रे तु व्रतस्नानं महामुनिम् अभ्यागच्छन् सुराः सर्वे तपःफलचिकीर्षवः। अब्रवीत् सुमहातेजा ब्रह्मा सुरुचिरं वचः ऋषिः त्वम् असि भद्रं ते स्व अर्जितैः कर्मभिः शुभैः। तमेव मुक्त्वा देवेशः त्रिदिवं पुनरभ्यगात्। विश्वामित्रः महातेजा भूयः तेपे महत्तपः। ततः कालेन महतां मेनकां परम अप्सराः पुष्करेषु नरश्रेष्ठ स्नातुं समुपचक्रमे। तां दरर्ष महातेजा मेनकां कुशिकात्मजः रूपेण अप्रतिमां तत्र विद्युतं जलदे यथा। कन्दर्पदर्पवशगः मुनिः ताम् इदम् अब्रवीत् अप्सरः स्वागतं ते अस्तु वस च इह मम आश्रमे अनुगृह्णीष्व भद्रं ते मदनेन विमोहितम्। इत्युक्ता सावरारोहा तत्र वासम् अकरोत्। तपसः हि महाविघ्नः विश्वामित्रम् उपागमत्। तस्यां वसन्त्यां वर्षाणि पञ्च च राघव विश्वामित्र आश्रमे सौम्ये सुखेन व्यतिचक्रमुः। अतः काले गते तस्मिन् विश्वामित्रः महामुनिः सव्रीड इव संवृत्तश्चिन्ताशोकपरायणः बुद्धिः मुनेः समुत्पन्ना स अमर्ष रघुनन्दन। सर्वं सुराणां कर्म एतत् तपो अपहरणं महत् अहोरात्र अपदेशेन गताः संवत्सरादश। मोह अभिभूतस्य विघ्नो अयं प्रत्युपस्थितः। स निश्वसन् मुनिवरः पश्चात्तापेन दुःखितः भीताम् अप्सरसं दृष्ट्वा वेपन्तीं प्राञ्जलिं स्थितां मेनकां मधुरैः वाक्यैः विसृज्य कुशिकात्मजः उत्तरं पर्वतं राम विश्वामित्रः जगामः। स कृत्वा नैष्टिकीं बुद्धिं जेतुकामः महायशाः कौशिकी तीरम् आसाद्य तपस्तेपे दुरासदं। तस्य वर्षसहस्राणि घोरं तप उपासतः। उत्तरे पर्वते राम देवतानाम् अभूत् भयम् आमन्त्रयन् समागम्य सर्वे स ऋषिगणाः सुराः महर्षिशब्दं लभतां साधु अयं कुशिकात्मजः।
देवतानां वचः श्रुत्वा सर्वलोकपितामहः अब्रवीत् मधुरं वाक्यं विश्वामित्रं तपोधनं महर्षे स्वागतं वत्स तपसा उग्रेण तोषितः महत्त्वं ऋषिमुख्यत्वं ददामि तव कौशिक ब्रह्मणस्तु वचः श्रुत्वा विश्वामित्रः तपोधनः प्राञ्जलिः प्रणतो भूत्वा प्रत्युवाच पितामहं ब्रह्मर्षि शब्दम् अतुलं स्व अर्जितैः कर्मभिः शुभैः यदि मे भगवानाः ततो अहं विजित इन्द्रियः तमुवाच ततो ब्रह्मा न तावत् त्वं जितेन्द्रियः यतः स्वमुनिशार्दूल इत्युक्त्वा त्रिदिवं गतः विप्रस्थितेषु देवेषु विश्वामित्रः महामुनिः ऊर्ध्वबाहुः निरालम्बः वायुभक्षः तपश्चरन् गर्भे पञ्चतपा भूत्वा वर्षासु आकाशसंश्रयः शिशिरे सलिलेशायी रात्रि अहानि तपोधनः एवं वर्षसहस्रं हि तपोघोरम् उपागमत् तस्मिन् सन्तप्यमाने तु विश्वामित्रे महामुनौ सन्तापः सुमहानासि सुराणां वासवस्य च रम्भाम् अप्सरसं शक्रः सर्वैः समगणैः उवाच आत्महितं वाक्यम् अहितं कौशिकस्य च इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 63तमः सर्गः सीतारामाभ्यां नमः। 64तमः सर्गः सुरकार्यं इदं रम्भे कर्तव्यं सुमहत्वया लोभनं कौशिकस्य इह काममोह समन्वितं तथा उक्ता सा अप्सरा रामसहस्राक्षेण धीमता विडीडिता प्राञ्जलिर्वाक्यं प्रत्युवाच सुरेश्वरम् अयं सुरपते घोरः विश्वामित्रः महामुनिः क्रोधम् उत्सृक्ष्यते घोरं मयि देव न संशयः ततो हि मे भयं देव प्रसादं कर्तुमर्हसि एवमुक्तः तया राम स भयं भीतया तदा तामुवाच सहस्राक्षः वेपमानं कृत अञ्जलिं मा वै क्षीरम्बे भद्रं ते कुरुष्व मम शासनं कोकिलः हृदयग्राही माधवे रुचिरद्रुमे अहं कन्दर्पसहितः स्थास्यामि तव पार्श्वतः तं ऋषिं कौशिकं भद्रे वेदयस्व तपस्विनं सा श्रुत्वा वचनं तस्य कृत्वा रूपमनुत्तमं लोभयामास ललिता विश्वामित्रं शुचिस्मिता कोकिलस्य तु शुश्राव वल्गुव्याहृतः स्वनं सम्प्रहृष्टेन मनसा च स च येनाम् अन्ववैक्षत अथ तस्य च शब्देन गीतेन अप्रतिमेन च दर्शनेन च रम्भायाः मुनिः सन्देहमागतः सहस्राक्षस्य तत्सर्वं विज्ञाय मुनिपुङ्गवः रम्भां क्रोधसमाविष्टः शशाप कुशिकात्मजः यन्मां लोभयसे रम्भे कामक्रोध जय ऐशिनं 10 वर्षसहस्राणि शैली स्थास्यसि दुर्भगे ब्राह्मणः सुमहातेजाः तपोबलसमन्वितः उद्धरिष्यति रम्भे त्वां मत्क्रोधकलुषीकृताम् एवमुक्त्वा महातेजाः विश्वामित्रः महामुनिः अशक्नुवन् धारयितुं कोपं सन्तापमात्मनः तस्य शापेन मकतारम्भा शैली तदा अभवत् वच श्रुत्वा सकन्दर्पः महर्षे च स च निर्गतः कोपेन च महातेजाः तपो अपकरणे कृते इन्द्रियैः अजितैः राम न लेभे शान्तिमात्मनः बभूव अस्य मनश्चिन्ता तपो अपहरणे कृते नैव क्रोधं गमिष्यामि न च वक्ष्ये कथञ्चन अथवा न उच्छ्वसिष्यामि संवत्सरशतान्यपि अहं हि शोषयिष्यामि आत्मानं विजितेन्द्रियः तावद्यावद् हि मे प्राप्तं ब्राह्मण्यं तपसा अर्जितम् अनुशुश्वसन् अभुञ्जानः तिष्ठेयं शाश्वतीः समाः न हि मे तप्यमानस्य क्षयं यास्यन्ति मूर्तयः एवं वर्षसहस्रस्य दीक्षां स मुनिपङ्गवः चकार अप्रतिमां लोके प्रतिज्ञां रघुनन्दन। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 64तमः सर्गः सीतारामाभ्यां नमः। 65तमः सर्गः अथ हैमवतीं रामादिशं त्यक्त्वा महामुनिः पूर्वां दिशमनुप्राप्य तपस्तेपे सुदारुणं मौनं वर्षसहस्रस्य कृत्वा व्रतमनुत्तमं चकार अप्रतिमं राम तपः परमदुष्करं पूर्णे वर्षसहस्रे तु काष्ठबोधं महामुनिं विघ्नैः बहुभिः आदूतं क्रोधः न अन्तरमाविशत् स कृत्वा निश्चयं राम तप आतिष्ठत अव्ययं तस्य वर्षसहस्रस्य व्रते पूर्णे व्रतः महाव्रतः भोक्तुमारब्धवान् अन्नं तस्मिन् काले रघुत्तमः इन्द्रः द्विजातिः भूत्वा तं सिद्धम् अन्नम् अयाचत तस्मै दत्त्वा तदा सिद्धं सर्वं विप्राय निश्चितः निःशेषिते अन्ने भगवान्
अभुक्त्वा एव महातपाः न किञ्चित् अवदद्विप्रं मौनव्रतम् उपासितः तथैव आसीत् पुनर्मौनम् अनुच्छ्वासं चकारः अथ वर्षसहस्रं च न उच्छ्वसन् मुनिपुङ्गवः तस्य अनुच्छ्वस्यमानस्य मूर्ध्नि धूमः व्यजायत त्रैलोक्यं येन सम्भ्रान्तम् आतापितम् इव अभवत् ततो देवश्रीगन्धर्वाः पन्नगौरराक्षसाः मोहिताः तपसा तस्य तेजसा मन्दरश्मयः कश्मल उपहताः सर्वे पितामहम् अथ अब्रुवन् बहुभिः कारणैः विश्वामित्रः महामुनिः लेभितः क्रोधितः चैव तपसा च अभिवर्धते न हि अस्य वृजिनं किञ्चित् दृश्यते सूक्ष्मम् अपि उत न दीयते यदि तु अस्य मनसा यद् अभीप्सितं विनाशयति त्रैलोक्यं तपसा सचराचरं व्याकुलाश्च दिशः सर्वाः न च किञ्चित् प्रकाशते सागराः क्षुभिताः सर्वे विशीर्यन्ते च पर्वताः प्रकम्पते च वसुधा वायुः वाति इह सङ्कुलः ब्रह्मन्न प्रतिजानीमः नास्तिकः जायते जनः सम्मूढमिव त्रैलोक्यं प्रक्षुभितमानसं भास्करः निष्प्रभश्चैव महर्षेः तस्य तेजसा बुद्धिं न कुरुते यावत् नाशे देव महामुनिः तावत् प्रसादः भगवन् अग्निरूपः महाद्युतिः कालाग्निना यथा पूर्वं त्रैलोक्यं दह्यते अखिलं देवराजं चिकीर्षेत् दीयताम् अस्य यन्मनः ततः सुरगणाः सर्वे पितामह पुरोगमाः विश्वामित्रं महात्मानं वाक्यं मधुरमब्रवन् ब्रह्मर्षे स्वागतं ते अस्तु तपसा स्म सुतोषिताः ब्राह्मण्यं तपसा उग्रेण प्राप्तवानसि कौशिक दीर्घमायुश्च ते ब्रह्मन् ददामि समरुद्गणः स्वस्ति प्राप्नुहि भद्रं ते गच्छ सौम्या यथा सुखं पितामहवचः श्रुत्वा सर्वेषां त्रिदिव ओकसां कृत्वा प्रणामं मुदितः व्याजहार महामुनिः ब्राह्मण्यं यदि मे प्राप्तं दीर्घम् आयुः तथैव च ओङ्कारो अथ वषट्कारः वेदाश्च वरयन्तु मां क्षत्रवेदविदां श्रेष्ठः ब्रह्मवेदविदामपि ब्रह्मपुत्रः वसिष्ठः मामेव वदतु देवताः यदि एवं परमः कामः कृतः यान्तु सुरषभाः ततः प्रसादितः देवैः वसिष्ठः जपताम्बरः सख्यं चकार ब्रह्मर्षिं एवम् अस्तु इति च अब्रवीत् ब्रह्मर्षित्वं न सन्देहः सर्वं सम्पद्यते तव इत्युक्त्वा देवताश्चापि सर्वां जग्मुः यथागतं विश्वामित्रः अपि धर्मात्मा लब्ध्वा ब्राह्मण्यम् उत्तमं पूजयामास ब्रह्मर्षिं वसिष्ठं जपताम्बरं कृतकामः महीं सर्वां चचार तपसि स्थितः एवं तु अनेन ब्राह्मण्यं प्राप्तं राम महात्मना एष राम मुनिश्रेष्ठः एष विग्रहवान् स्थपः एष धर्मपरः नित्यं वीर्यस्य एष परायणम् एवमुक्त्वा महातेजाः विरराम द्विजोत्तमः शतानन्दवचः श्रुत्वा रामलक्ष्मणसन्निधौ जनकः प्राञ्जलिर्वाक्यम् उवाच कुशिकात्मजं धन्यो अस्मि अनुगृहीतो अस्मि यस्य मे मुनिपुङ्गवः यज्ञं काकुत्स्थसहितः प्राप्तवानसि कौशिक पावितो अहं त्वया ब्रह्मन् दर्शनेन महामुने गुणाः बहुविधाः प्राप्ताः तव सन्दर्शनात् मया विस्तरेण च वै ब्रह्मन् कीर्ति आत्मानं महत्तपः श्रुतं मया महातेजः रामेण च महात्मना सदस्यैः प्राप्य च सदः श्रुताः ते बहवो गुणाः अप्रमेयं तपः तुभ्यम् अप्रमेयं च ते बलम् अप्रमेया गुणाश्च एव नित्यं ते कुशिकात्मज तृप्तिः आश्चर्यभूतानां कथानां नास्ति मे विभो कर्मकालः मुनिश्रेष्ठ लम्बते रविमण्डलं श्वप्रभाते महातेजः द्रष्टुमर्हसि मां पुनः स्वागतं जपतां श्रेष्ठ माम् अनुज्ञातुमर्हसि एव मुक्तः मुनिवरः प्रशस्य पुरुषशवं विससर्ज आशु जनकं
प्रीतमनाः तदा एवम् उक्त्वा मुनिश्रेष्ठं वैदेहः मिथिलाधिपः प्रदक्षिणं चकार आशु स उपाध्यायः स बान्धवः विश्वामित्रो अपि धर्मात्मा सः रामः स लक्ष्मणः स्ववासम् अभिचक्राम पूज्यमानः महात्मभिः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 65तमः सर्गः। सीतारामाभ्यां नमः। 66तमः सर्गः। ततः प्रभाते विमले कृतकर्मा नराधिपः विश्वामित्रं महात्मानम् आजुहाव स राघवं तम् अर्चयित्वा धर्मात्मा शास्त्रदृष्टेन कर्मणा राघवौ च महात्मानौ तदा वाक्यमुवाचः भगवन् स्वागतं ते अस्तु किं करोमि तव अनघ भवान् आज्ञापयतु माम् आज्ञाप्यः भवता हि अहम् एवमुक्तः स धर्मात्मा जनकेन महात्मना प्रत्युवाच मुनिश्रेष्ठः वाक्यं वाक्यविशारदः पुत्रौ दशरथस्य इमौ क्षत्रियौ लोकविश्रुतौ द्रष्टुकामौ धनुश्रेष्ठं यदि एतत्त्वयि तिष्ठति एतद्दर्शय भद्रं ते कृतकामौ नृपात्मजौ दर्शनात् अस्य धनुषः यथा इष्टं प्रतियास्यतः एवमुक्तस्तु जनकः प्रत्युवाच महामुनिं श्रूयतामस्य धनुषः यदर्थं इह तिष्ठति देवरात इति ख्यातः निमेहे ज्येष्ठः महीपतिः न्यासः अयं तस्य भगवन् हस्ते दत्तः महात्मनः दक्षयज्ञवदे पूर्वं धनुरायम्य वीर्यवान् विद्वंस्य 3 रोषात् स लीलम् इदम् अब्रवीत् यस्मात् भागार्थिनः भागं न आकल्पयत मे सुराः वर अङ्गानि महार्गाणि धनुषा शातयामि वः ततो विमनसः सर्वे देवा वै मुनिपुङ्गवः प्रसादयन्त देवेशं तेषां प्रीतः अभवद्भवः प्रीतियुक्तस्तु सर्वेषां ददौ तेषां महात्मना तदेतद्देवदेवस्य धनुरत्नं महात्मनः न्यासभूतं तदा न्यस्तम् अस्माकं पूर्वजे विभौ अथ मे कृशतः क्षेत्रं लाङ्गलात् उत्थिता ततः क्षेत्रं शोधयता लब्धा नाम्ना सीता इति विश्रुता भूतलात् उत्थिता सा तु व्यवर्धत मम आत्मजा वीर्यशुल्का इति मे कन्या स्थापिता इयम् अयोनिजा भूतलात् उत्थितं तां तु वर्धमाना मम आत्मजा वरयामासुः आगत्य राजानः मुनिपुङ्गव तेषां वरयतां कन्यां सर्वेषां पृथिवीक्षितां वीर्यशुल्क इति भगवन् न ददामि सुतामहं ततः सर्वे नृपतयः समेत्य मुनिपुङ्गव मिथिलाम् अपि उपागम्य वीर्यं जिज्ञासवः तथा तेषां जिज्ञासमानानां शैवं धनुः उपाकृतं न शेकुः ग्रहणे तस्य धनुषः तोलने अपि वा तेषां वीर्यम् अल्पं ज्ञात्वा महामुने प्रति आख्याता नृपतयः तन्निबोध तपोदन ततः परमकोपेन राजानः मुनिपुङ्गव अरुन्धन् मिथिलां सर्वे वीर्यसन्देहमागताः आत्मानम् अवधूतं मे विज्ञाय नृपपुङ्गवाः रोषेण महताविष्टाः पीडयन् मिथिलां पुरीं ततः संवत्सरे पूर्णे क्षयं यातानि सर्वशः साधनानि मुनिश्रेष्ठ ततो अहं वृषदुःखितः ततो देवगणान् सर्वान् तपसाः अहं प्रसादयं ददुश्च परमप्रीताः चतुरङ्गबलं सुराः ततो भग्नाः नृपतयः हन्यमानाः दिशो ययुः अवीर्या वीर्यसन्दिग्धा स अमात्याः पापकारिणः तदेतत् पुरुषार्दूल धनुः परमभास्वरं रामलक्ष्मणयोः चापि दर्शयिष्यामि सुव्रत यदि अस्य धनुषः रामः कुर्यात् आरोपणं मुने सुताम् अयोनिजां सीतां दद्यां दाशरथेः अहम्। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 66तमः सर्गः। सीतारामाभ्यां नमः। 67तमः सर्गः। जनकस्य वच श्रुत्वा विश्वामित्रः महामुनिः धनुर्दर्शय रामाय इति होवाच पार्थिवं ततः स राजा जनकः सचिवान् व्याधिदेशः धनुरानीयतां दिव्यं गन्धमाल्यानुलेपितं जनकेन समादिष्टाः सचिवाः प्राविशन्पुरं तद्धनुः पुरतः कृत्वा निर्जग्मुहुर् अमितवोजसः नृणां शतानि 50 आयतानां महात्मनां मञ्जूषाम् 8 चक्रान्तां
ऊहुते कथञ्चन तामादाय सुमञ्जूषाम् आयसीं यत्र तद्धनुः सुरोपमं ते जनकम् ऊचुः नृपतिमन्त्रिणः इदं धनुर्वरं राजन् पूजितं सर्वराजभिः मिथिलाधिप राजेन्द्र दर्शनीयं यदि इच्छसि तेषां नृपः वच श्रुत्वा कृताञ्जलिः अभाषत विश्वामित्रं महात्मानं तौ उभौ रामलक्ष्मणौ इदं धनुर्वरं ब्रह्मन् जनकैः अभिपूजितं राजभिः च महावीर्यैः अशक्तैः पूरितं तदा न एतत् सुरगणाः सर्वे स असुरा न च राक्षसाः गन्धर्वयच्च प्रवराः स किन्नरमहाउरगाः क्व गतिः मानुषाणां च धनुषस्य प्रपूरणे आरोपणे समायोगे वेपने तोलने तथा एतद्धनुषां श्रेष्ठमानीतं मुनिपुङ्गव दर्शय एतन्महाभाग अनयोः राजपुत्रयोः विश्वामित्रः स रामस्तु श्रुत्वा जनकभाषितं वत्स राम धनुपश्य इति राघवमब्रवीत् महर्षेः वचनात् रामः यत्र तिष्ठति तद्धनुः मञ्जूषां ताम् अपावृत्य दृष्ट्वा धनुरथ अब्रवीत् इदं धनुर्वरं दिव्यं संस्पृशामि इह पाणिना यत्नवांश्च भविष्यामि तोलने पूरणेऽपि वा भाडम् इति अब्रवीत् राजा मुनिश्च समभाषत लीलया स धनुर्मध्ये जग्राह वचनात् मुनेः पश्यतां नृसहस्राणां बहूनां रघुनन्दनः आरोपयत् स धर्मात्मा स लीलम् इव तद्धनुः आरोपयित्वा मौर्वीं च पूरयामास तद्धनुः तद्भवञ्च धनुर्मध्ये नरश्रेष्ठः महायशाः तस्य शब्दः महान् आसीत् निर्गात समनिस्वनः भूमिकम्पश्च सुमहान् पर्वतस्य इव दीर्यतः निपेतुश्च नराः सर्वे तेन शब्देन मोहिताः वर्जयित्वा मुनिवरं राजानं तौ च राघवौ प्रत्याश्वस्ते जने तस्मिन् राजा विगतसाध्वसः उवाच प्राञ्जलिः वाक्यं वाक्यज्ञः मुनिपुङ्गवं भगवन् दृष्टवीर्यो मे रामो दशरथात्मजः अत्यद्भुतम् अचिन्त्यं च अतर्कितम् इदं मया जनकानां कुले कीर्तिम् आहरिष्यति मे सुधा सीता भर्तारमासाद्य रामं दशरथात्मजं मम सत्या प्रतिज्ञा सा वीर्यशुल्का इति कौशिकः सीता प्राणैः बहुमता देया रामाय मे सुता भवतः अनुमते ब्रह्मन् शीघ्रं गच्छन्तु मन्त्रिणः मम कौशिक भद्रं ते अयोध्यां त्वरितारतैः राजानं प्रशितैः वाक्यैः आनयन्तु पुरं मम प्रदानं वीर्यशुल्काय कथयन्तु स सर्वशः मुनिगुप्तौ च काकुस्थौ कथयन्तु नृपाय वै प्रीतियुक्तं तु राजानम् आनयन्तु सुशीघ्रगाः कौशिकस्तु तथा इत्याह राजा च आभाष्य मन्त्रिणः अयोध्यां प्रेषयामास धर्मात्मा कृतशासनान् यथावृत्तं समाख्यातुम् आनेतुं च नृपं तथा इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 67तमः सर्गः सीतारामाभ्यां नमः 68तमः सर्गः जनकेन समादिष्टा दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिता मार्गे ते अयोध्यां प्राविशन्पुरीं ते राजवचनात् गत्वा राजवेश्म प्रवेशिताः ददृशुः देवसङ्काशं वृद्धं दशरथं नृपं बद्ध अञ्जलिपुटाः सर्वे दूताः विगतसाध्वसाः राजानं प्रश्रितं वाक्यम् अब्रुवन् मधुराक्षरं मैथिलः जनकः राजा स अग्निहोत्रपुरस्कृतः मुहुर्मुहुः मधुरया स्नेहसंरक्तया गिरा कुशलं च अव्ययं चैव स उपाध्याय पुरोहितं जनकः त्वा महाराज पृच्छते स पुरस्सरं पृष्ट्वा कुशलमव्यग्रं वैदेहः मिथिलाधिपः कौशिक अनुमते वाक्यं भवन्तम् इदमब्रवीत् पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का मम आत्मजा राजानश्च कृत अमर्षा निर्वीर्याः विमुखीकृताः सायं मम सुता राजन् विश्वामित्रपुरस्कृतैः यदृच्छया आगतैः राजन् निर्जिता तव पुत्रकैः तच्च रत्नं धनुर्दिव्यं मध्ये भग्नं महात्मना रामेण हि महाबाहो महत्यां जनसंसदि अस्मै देया मया सीता वीर्यशुल्का महात्मने प्रतिज्ञां तर्तुमिच्छामि तद् अनुज्ञातुमर्हसि स उपाध्यायः महाराजा पुरोहित पुरस्कृतः शीघ्रमागच्छ भद्रं ते द्रष्टुमर्हसि राघवौ प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि पुत्रयोः उभयोः एव
प्रीतिं त्वम् उपलप्स्यसे। एवं विदेह अधिपतिः मधुरं वाक्यम् अब्रवीत्। विश्वामित्र अभ्यनुज्ञातः शतानन्दमते स्थितः। दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः। वसिष्ठं वामदेवं च मन्त्रिणश्चैवम् अब्रवीत्। गुप्तः कुशिकपुत्रेण कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा विदेहेषु वसति असौ। दृष्टवीर्यस्तु काकुत्स्थः जनकेन महात्मना। सम्प्रदानं सुधायाः तु राघवे कर्तुमिच्छति। यदि वः रोचते वृत्तं जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः। मन्त्रिणः बाणमित्याहुः सह सर्वैः महर्षिभिः। सुप्रीतश्च अब्रवीत् राजा श्वः यात्रा इति च मन्त्रिणः। मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः। ऊचुः प्रमुदिताः सर्वे गुणैः सर्वैः समन्विताः। इतिहासे श्रीमद् रामायणे वाल्मीके आदिकाव्ये बालकाण्डे 68तमः सर्गः। सीतारामाभ्यां नमः। 59तमः सर्गः। ततो रात्र्यां व्यतीतायां स उपाध्यायः स बान्धवः राजा दशरथः हृष्टः सुमन्त्रम् इदमब्रवीत्। अद्य सर्वे धनाध्यक्षाः धनमाधाय पुष्कलं व्रजन्तु अग्रे सुविहिताः नानारत्नसमन्विताः। चतुरङ्गबलं चापि शीघ्रं निर्यातु सर्वशः। मम आज्ञा समकालं च यानं युग्यम् अनुत्तमं। वसिष्ठः वामदेवश्च जाबालिरथकाश्यपः मार्कण्डेयः तु दीर्घायुः ऋषिः कात्यायनः तथा। एते द्विजाः प्रयान्तु अग्रे स्यन्दनं योजयस्व मे। यथा काल अत्येह न स्यात् दूता हि त्वरयन्ति मां। वचनाच्च नरेन्द्रस्य सेना च चतुरङ्गिणी राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतो अन्वयात्। गत्वा चतुरहं मार्गं विदेहान् अभ्युपेयिवान्। राजा च जनकः श्रीमान् श्रुत्वा पूजामकल्पयत्। ततो राजानमासाद्य वृद्धं दशरथं नृपं। मुदितः जनकः राजा प्रहर्षं परमं ययौ। उवाच वचनं श्रेष्ठः नरश्रेष्ठं मुदान्वितं। स्वागतं ते नरश्रेष्ठ दिष्टया प्राप्तोऽसि राघव। पुत्रयोः उभयोः प्रीतिं लप्स्यसे वीर्यनिर्जितां। दिष्टया प्राप्तः महातेजा वसिष्ठः भगवान् ऋषिः सह सर्वैः द्विजश्रेष्ठैः देवैरिव शतक्रतुः। दिष्टया मे निर्जिता विघ्ना दिष्टया मे पूजितं कुलं। राघवैः सह सम्बन्धात् वीर्यश्रेष्ठैः महाबलैः। श्वः प्रभाते नरेन्द्र त्वं संवर्तयितुमर्हसि। यज्ञस्य अन्ते नरश्रेष्ठ विवाहं ऋषिसत्तमैः। तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिं। प्रतिग्रहः दातृवशः श्रुतं एतत् मया पुरा। यथा वक्ष्यसि धर्मज्ञ तत्करिष्यामहे वयं। तद्धर्मिष्ठं यशस्यं च वचनं सत्यवादिनः। श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः। ततः सर्वे मुनिगणाः परस्परसमागमे हर्षेण महता युक्ताः तां रात्रिम् अवसन् सुखम्। अथ रामः महातेजा लक्ष्मणेन समं ययौ विश्वामित्रं पुरस्कृत्य पितुः पादौ उपस्पृशन्। राजा च राघवो पुत्रौ निशाम्य परिहर्षितः। उवाच परमप्रीतः जनकेन अभिपूजितः। जनकः अभिमहातेजाः क्रिया धर्मेण तत्त्ववित्। यज्ञस्य च सुधाभ्यां च कृत्वा रात्रिम् उवासः। इतिहासे श्रीमद् रामायणे वाल्मीके आदिकाव्ये बालकाण्डे 59तमः सर्गः। सीतारामाभ्यां नमः। 70तमः सर्गः। ततः प्रभाते जनकः कृतकर्मा महर्षिभिः। उवाच वाक्यं वाक्यकः शतानन्दं पुरोहितं। भ्राता मम महातेजा वीर्यवान् अतिधार्मिकः कुशध्वज इति ख्यातः पुरीम् अद्यवसत् शुभां वार्याफलपर्यन्तां पिबन् इच्छुमतीं नदीं साङ्काश्यां पुण्यसङ्काशां विमानम् इव पुष्पकं। तमहं द्रष्टुमिच्छामि यज्ञगोप्ता स मे मतः। प्रीतिं सह अपि महातेजा इमां भोक्ता मया सह। एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिदव्यग्रा जनकः तान् समादिशत्। शासनात् नरेन्द्रस्य प्रयैः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुम् इन्द्र आज्ञया यथा।
साङ्काश्यां ते समागम्य ददृशुश्च कुशध्वजं निवेदयन् यथावृत्तं जनकस्य च चिन्तितं तद्वृत्तं नृपतिः श्रुत्वा दूतश्रेष्ठैः महाजवैः आज्ञयातो नरेन्द्रस्य आजगाम कुशध्वजः स ददर्श महात्मानं जनकं धर्मवत्सलं सः अभिवाद्य शतानन्दं जनकं च अतिधार्मिकं राजार्हं परमं दिव्यम् आसनं सः अद्य अरोहत उपाविष्टौ उभौ तौ तु भ्रातरौ अति अमितद्युति प्रेषयामासुतुः वीरौ मन्त्रिश्रेष्ठं सुदामनं गच्छ मन्त्रिपते शीघ्रम् इक्ष्वाकुम् अमितप्रभम् आत्मजैः सह दुर्दर्शम् आनयस्व स मन्त्रिणम् औपकार्यां स गत्वा तु रघूणां कुलवर्धनम् ददर्श शिरसा च येनम् अभिवाद्य इदमब्रवीत् अयोध्या अधिपते वीर वैदेहः मिथिलाधिपः स त्वां द्रष्टुं व्यवसितः स उपाध्याय पुरोहितं मन्त्रिश्रेष्ठवच श्रुत्वा राजा स ऋषिगणस्तथा स बन्धुः अगमत्तत्र जनकः यत्र वर्तते राजा च मन्त्रिसहितः स उपाध्यायः स बान्धवः वाक्यं वाक्यविदां श्रेष्ठः वैदेहम् इदमब्रवीत् विदितं ते महाराज इक्ष्वाकु कुलदैवतं वक्ता सर्वेषु कृत्येषु वसिष्ठः भगवान् ऋषिः विश्वामित्र अभ्यनुज्ञातः सः सर्वैः महर्षिभिः एष वच्यति धर्मात्मा वसिष्ठः मे यथाक्रमं तूष्णीभूते दशरथे वसिष्ठः भगवान् ऋषिः उवाच वाक्यं वाक्यङ्कः वैदेहं स पुरोदसम् अव्यक्तप्रभवः ब्रह्मा शाश्वतः नित्यः अव्ययः तस्मात् मरीचिः सञ्जज्ञे मरीचेः कश्यपत्सुतः विवस्वान् कश्यपाज्जज्ञे मनुः वैवस्वतः स्मृतः मनुः प्रजापतिः पूर्वम् इक्ष्वाकुश्च मनोः सुतः तम् इक्ष्वाकुम् अयोध्यायां राजानं विधिपूर्वकम् इक्ष्वाकोः तो सुतः श्रीमान् कुक्षिः इत्येव विश्रुतः कुक्षेः अथ आत्मजः श्रीमान् विकुक्षिः उदपद्यत विकुक्षेः तु महातेज बाणः पुत्रप्रतापवान् बाणस्य तु महातेज अनरण्यः प्रतापवान् अनरण्यात् पृथुः जज्ञे त्रिशङ्कुः तु पृतोः अपि त्रिशङ्कोः अभवत् पुत्रः दुन्दुमारः महायशाः दुन्दुमारान् महातेज युवनाश्वः महारथः युवनाश्वसुतः च आसीत् मान्दाता पृथिवीपतिः मान्दातुः तु सुतः श्रीमान् सुसन्धिः उदपद्यत सुसन्धेः अपि पुत्रौ द्वौ ध्रुवसन्धिः प्रसेनजित् यशस्वी ध्रुवसन्धेः तु भरतः नामतः भरता तु महातेज असितः नाम जायतः यस्य एते प्रतिराजानः उदपद्यन्त शत्रवः हैहेयाः तालजङ्गाश्च शूराश्च शशबिन्दवः तांश्च स प्रतियुध्यन्वै युद्धे राजा प्रवासितः हिमवन्तम् उपागम्य भार्याभ्यां सहितः तदा असितः अल्पबलः राजा कालधर्मम् उपेयुवान् द्वे च अस्य भार्ये गर्भिण्यौ बभूवतुः इति श्रुतिः एका गर्भविनाशार्थं सपत्ने सगरं ददौ ततः शैलवरे रम्ये बभूव अभिरतः मुनिः भार्गवश्चवनः नाम हिमवन्तमुपासितः तत्र च एका महाभागा भार्गवं देववर्चसं भवन्दे पद्मपत्राक्षि काङ्क्षन्ति सुतम् उत्तमं तं ऋषिं सा अभ्युपगम्य कालिन्दी च अभ्यवादयत् स ताम् अभ्यवदत् विप्रः पुत्र ईप्सुं पुत्रजन्मनि तव कुक्षौ महाभागे सुपुत्रः सुमहाबलः महावीर्यः महातेजाः अचिरात् सञ्जनिष्यति घरेण सहितः श्रीमान् मा शुचः कमलेक्षणे चवनं च नमस्कृत्य राजपुत्री पतिव्रता पत्या विरहिता तस्मात् पुत्रं देवी व्यजायत सपत्न्या तु गरः तस्यै दत्तः गर्भजिगांसया सखतेन गरेण एव सञ्जातः सगरः अभवत् सगरस्य असमञ्जात् अत अंशुमान् दिलीपः अंशुमतः पुत्रः दिलीपस्य भगीरथात् ककुस्तात् च रघुः तथा रघोः तु पुत्रस्तेजस्वी प्रवृद्धः पुरुषादकः कल्माषपादः अभ्यभवत् तस्मात् जातस्तु शङ्कणः सुदर्शनः शङ्कणस्य अग्निवर्णः सुदर्शनात् शीघ्रगः तु अग्निवर्णस्य शीघ्रगस्य मरुः सुतः मरोः पशुशुकः
आसीत् अम्बरीषः पशुश्रुकात् अम्बरीषस्य पुत्रः अभूत् नहुषश्च महीपतिः नहुषस्य ययातिस्तु नाभागः तु ययातिजः नाभागस्य बभूव अजः अजात् दशरथः अभवत् अस्मात् दशरथात् जातौ भ्रातरौ रामलक्ष्मणौ आदिवंशविशुद्धानां राज्ञां परमधर्मिणाम् इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोः अर्थे त्वत्सुते वरये नृप सदृशाभ्यां नरश्रेष्ठ सदृशे दातुमर्हसि। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 70तमः सर्गः। सीतारामाभ्यां नमः।